शृणुष्व मुनिशार्दूला सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीप्यमानं मुकुटम् अस्फुरन् मकरकुण्डलं ध्यात्वा सहस्रकीर्णम् स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे मे विद्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्माद्रिणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धः प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूला सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीप्यमानं मुकुटम् अस्फुरन् मकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे मे विद्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्माद्रिणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धः प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूला सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीप्यमानं मुकुटम् अस्फुरन् मकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे मे विद्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्माद्रिणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धः प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूला सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं दे दीप्यमानं मुकुटम् अस्फुरन् मकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे मे विद्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्माद्रिणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धः प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः
सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूला सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकम्। देदीप्यमानं मुकुटम् स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे विद्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मधृनिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः। स्कन्धः प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूला सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकम्। देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे विद्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मधृनिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः। स्कन्धः प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूला सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकम्। देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे विद्युतिः नेत्रे दीनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मधृनिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः। स्कन्धः प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूला सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकम्। देदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे विद्युतिः
नेत्रे दीनमनिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्माद्रिनिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः। स्कन्धः प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थ मानसः। स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूला सूर्यस्य कवचं शुभं। शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं। देदीप्यमानं मुकुटं स्फुरन् मकरकुण्डलं। ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे विद्युतिः। नेत्रे दीनमनिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्माद्रिनिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः। स्कन्धः प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थ मानसः। स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूला सूर्यस्य कवचं शुभं। शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं। देदीप्यमानं मुकुटं स्फुरन् मकरकुण्डलं। ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे विद्युतिः। नेत्रे दीनमनिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्माद्रिनिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः। स्कन्धः प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थ मानसः। स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। शृणुष्व मुनिशार्दूला सूर्यस्य कवचं शुभं। शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं। देदीप्यमानं मुकुटं स्फुरन् मकरकुण्डलं। ध्यात्वा सहस्रकीर्णं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे विद्युतिः। नेत्रे दीनमनिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्माद्रिनिः पातु वदनं वेदवाहनः। जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः। स्कन्धः प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भुर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थ मानसः। स रोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। इति श्री सूर्यकवच स्तोत्रम्
सम्पूर्णं